ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे अलब्ध्वातिशयं यस्माद्व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने। नैष्कर्म्यसिद्धौ द्वितीयेऽध्याये षट्पञ्चाशत्तमः श्लोकः। आत्मना चाविना भावम् अथवा विलयं व्रजेत् न तु पक्षान्तरं यायात् अतश्चाहन्धियोच्यते। अहम् इति शब्दः, अहम् इति प्रत्ययश्च अहंकारं बोधयतः। तस्मात् यदि अहंकारः अनात्मा तर्हि अहं ब्रह्मास्मि इत्यत्र अनात्मभूतस्य अहंकारस्य ब्रह्मणा सह सामानाधिकरण्यं श्रूयते इति कृत्वा वेदान्तिनः इष्टं न सिद्ध्यति। महावाक्यस्य वेदान्तिना इष्टः यः अर्थः स न सिद्ध्यति, जीवब्रह्म ऐक्यरूपः अर्थः न सिद्ध्यति इति आक्षेपः। तस्य समाधानत्वेन सिद्धान्ती अहम् इति शब्दः, अहम् इति प्रत्ययश्च आत्मानं बोधयतः, आत्मानं ज्ञापयतः इत्येतत् साधयति। तत्र चतुष्पञ्चाशत्तमे श्लोके लक्षणया कथम् अहम् इति शब्दः प्रत्ययश्च आत्मानं बोधयतः, प्रत्यगात्मानं बोधयतः इत्येतत् साधितम्। पञ्चपञ्चाशत्तमे श्लोके गौण्यावृत्त्या उपचारेण कथम् अहं वृत्तिः अथवा अहं वृत्तिः इत्युक्ते अहम् इति प्रत्ययः, अहम् इति शब्दः च अवगन्तव्यो भवति। अहम् इति शब्दः, अहम् इति प्रत्ययश्च कथं गौण्यावृत्त्या आत्मानं बोधयतः इत्येतत् पञ्चपञ्चाशत्तमे श्लोके प्रतिपादितम्। इदानीम् अस्मिन् श्लोके षट्पञ्चाशत्तमे श्लोके अहम् इति शब्दः अथवा अहम् इति प्रत्ययः, अत्र वस्तुतः प्रत्यय एवोच्यते अहं धिया इति, किन्तु शब्दश्च ग्रहीतव्यो भवति। वाच्यार्थत्वेन इत्युक्ते मुख्यया वृत्त्या पूर्वमुक्तमासीत् खलु प्रसिद्धा किमासीत् तत्र प्रसिद्धलक्षणा गुणवृत्तिभिरित्युक्तमासीत्। प्रसिद्धवृत्त्या
लक्षणावृत्त्या गुणवृत्त्या इति। तत्र लक्षणावृत्त्या गौण्यावृत्त्या च कथम् अहं वृत्तिः आत्मानं बोधयति इत्येतत् पूर्वमुक्तम्। इदानीं प्रसिद्धया वृत्त्या, प्रसिद्धया इत्युक्ते वाच्यार्थत्वेन अभिधया वृत्त्या इत्यर्थः। अभिधावृत्तिरित्युच्यते। अभिधावृत्त्या इत्युक्ते वाच्यार्थत्वेन अहम् इति प्रत्ययः प्रत्यगात्मानं बोधयति तत् कथम् इत्येतदिदानीं प्रतिपाद्यते। तत्र अन्वयः अहङ्कारः च आत्मना अविनाभावं व्रजेत् अथवा विलयं व्रजेत् विरामः पक्षान्तरं तु न यायात्। पक्षान्तरं तु न यायात् विरामः। अतः च अहन्धिया आत्मा उच्यते विरामः। अहङ्कारः आत्मना अविनाभावं व्रजेत् इत्युक्ते यदा यदा अहङ्कारो वर्तते तदा तदा तेन सह आत्माप्यस्ति। आत्मानं विना अहङ्कारः न कदाचित् तिष्ठति। अहङ्कारः कदाचित् स्वातन्त्र्येण न तिष्ठति। सुषुप्तौ न जाग्रति वा स्वप्ने वा यदा अहङ्कारो वर्तते, जाग्रति स्वप्ने च अहङ्कारः अनुभूयते। अहमस्मीति यदा वदामि तदा अहङ्कारः अनुभूयते। तदा आत्मापि वर्तते इति कृत्वा यदा यदा अहङ्कारः वर्तते तदा तदा आत्माप्यस्ति इति कृत्वा अहङ्कारस्य आत्मना अविनाभावो वर्तते। अथवा विलयं व्रजेत्, अथवा कदाचित् अहङ्कारः विलयं गच्छति, अहङ्कारः लीनो भवति यथा सुषुप्तौ। कदाचित् अहङ्कारः नास्ति, यदा अस्ति तदा आत्मापि वर्तते, आत्मना सह एव वर्तते। पक्षान्तरं तु न यायात्। अहङ्कारः कदाचित् पक्षान्तरं न व्रजति इत्युक्ते यदि अहङ्कारः तिष्ठति तदा आत्मना सह एव तिष्ठति। अथवा द्वितीयः पक्षः कः इति चेत् विलयगमनं, विलयं गच्छति। यदि तिष्ठति चेत् आत्मना सह एव तिष्ठति। अयमेकः पक्षः। अपरः पक्षः विलयगमनम्। एताभ्यां पक्षाभ्याम् अन्यः कोऽपि पक्षः नास्ति। इत्युक्ते अहङ्कारस्य अन्यत् किञ्चिन्न भवितुमर्हति। अहं स्वातन्त्र्येण तिष्ठामि अहं तिष्ठामि किन्तु आत्मना सह न तिष्ठामि, आत्मानं विना स्वातन्त्र्येण तिष्ठामि इति पक्षः अहङ्कारस्य कदाचिन्न सम्भवति। तस्मादेवोक्तं पक्षान्तरं तु न यायादिति। अतः च अहन्धिया आत्मा उच्यते। अतः अहं धिया, अहं प्रत्ययेन, अहं वृत्त्या आत्मा एव आत्मा उच्यते। अत्र आत्मा उच्यते अनेन किम् अवगन्तव्यमित्युक्ते शुद्धः आत्मा अहन्धिया नोच्यते,
कुतः इति चेत् शुद्धः आत्मा अहं प्रत्ययस्य वाच्यार्थो न भवितुमर्हति। लक्षणया वृत्त्या शुद्धः आत्मा प्रतिपाद्यते, किन्तु यदा उच्यते इत्यनेन किं गृह्यते? वाच्यार्थत्वं। यदा वाच्यार्थत्वेन अहं शब्दः आत्मानं बोधयति अथवा अहं प्रत्ययः आत्मानं बोधयति, तदा केवलम् आत्मानं न बोधयति, किन्तु अहङ्कारविशिष्टम् आत्मानं बोधयति। तत्र अहङ्कारः अस्ति, यद्यप्यहङ्कारः अस्ति तेन सह आत्मापि तिष्ठति इति कृत्वा अहङ्कारसहितमात्मानम् अहङ्कारविशिष्टमात्मानम् अहं प्रत्ययः वाच्यार्थत्वेन बोधयति, अभिधया वृत्त्या बोधयति इत्यभिप्रायः। अत्र व्याख्यानं पठामः चन्द्रिकायाम्। इदानीम् अंतःकरणविशिष्टे अहं शब्दस्य मुख्यवृत्त्यापि वृत्तिरस्ति इत्याह आत्मना चेति। इदानीम् अस्मिन् श्लोके अंतःकरणविशिष्टे आत्मनि, न तु शुद्धः आत्मा किन्तु अंतःकरणविशिष्टः आत्मा, तस्मिन् आत्मनि अहं शब्दस्य मुख्यवृत्त्यापि वृत्तिरस्ति। मुख्यया वृत्त्या अपि अहं शब्दस्य अपि च अहं प्रत्ययस्य वृत्तिरस्ति इत्युक्ते बोधकत्वमस्ति इत्याह आत्मना चेति। अहङ्कारो हि स्वस्थितौ आत्मना च अविनाभावं प्राप्नुयात्। अहङ्कारः स्वस्थितौ यदा अहङ्कारः तिष्ठति तदा आत्मना अविनाभावं प्राप्नुयात्। आत्मना सह अविनाभावं प्राप्नोति, आत्मानं विना न तिष्ठति। अन्यथा तस्य नाश एव। अन्यथा यदि आत्मानं विना तिष्ठति इति चेत् कदाचित् तथा न भवितुमर्हति। द्वितीया स्थितिः कीदृशी वर्तते इति चेत् नाश एव अस्ति। कदाचित् अहङ्कारः स्थितः दृश्यते, यदा स्थितो दृश्यते तदा आत्मना सह एव दृश्यते, अन्यथा नष्टो दृश्यते, नष्टः ज्ञायते। नाश एव न पुनः पक्षान्तरमस्ति। तृतीयः पक्षः कदाचिन्न भवितुमर्हति। न पुनर्विद्यमानस्यैव आत्मव्यतिरेकेण क्षणमप्यवस्थानमस्ति। विद्यमानस्य एव आत्मनः, अत्र पक्षान्तरम् इत्यनेन किं विवक्षितम् इत्येतदुच्यते व्याख्याने। विद्यमानस्यैव अहङ्कारस्य आत्मव्यतिरेकेण क्षणमप्यवस्थानं न अस्ति। यदा अहङ्कारः विद्यते किन्तु आत्मव्यतिरेकेण विद्यते इति क्षणमपि न भवितुमर्हति। तथा च अहं शब्देन आत्मोच्यते इत्यर्थः। तस्मात् अहं शब्देन आत्मा उच्यते। कीदृशः आत्मा? न तु शुद्धः, अहङ्कारविशिष्टः। अहं धिया, अहं धी हेतुना अहं शब्देन इति यावत्। अत्र श्लोके अहं धिया इत्यस्ति, तस्य एवमर्थः करणीयः। अहं धिया इत्युक्ते
अहम धी हेतुना अहम शब्देन इति। वस्तुतः अत्र प्रमुखतः शब्दः एव विवक्षितः। तस्मात् अहम धी हेतुना अहम शब्देन यदा वयं वृत्तिम् उद्दिश्य विचारं कुर्मः तदा शब्दः एव तत्र प्रायः विषयीक्रियते। शब्दापेक्षया एव मुख्या वृत्तिः गौणी वृत्तिः इत्युच्यते। शब्दस्यैव अर्थेन सह यः सम्बन्धो वर्तते स एवात्रोच्यते। तस्मात् प्रमुखतः अहं शब्देन तत्र अहं धीः अपि शब्दजन्या धीः अपि विवक्षिता भवति। अग्रिमः श्लोकः तत्र सम्बन्धः कीदृक् पुनर्वस्तु लक्ष्यम् नामादिभ्यः परो भूमा निष्कलोकारको क्रियः स एवात्मवतामात्मा स्वतः सिद्धः स एव नः। कीदृक् पुनर्वस्तु लक्ष्यं तत्र आत्मा अहं शब्दस्य लक्ष्यार्थः भवति इत्येतत् पूर्वमुक्तमासीत्। इत्युक्ते आत्मा लक्ष्यार्थोऽपि भवति वाच्यार्थोऽपि भवति। यदि वाच्यार्थः अहङ्कारविशिष्टः आत्मा तर्हि लक्ष्यं लक्ष्यार्थः कीदृशः तदुच्यते। यः नामादिभ्यः परः भूमा निष्कलः अकारकः अक्रियः सः एव आत्मवताम् आत्मा सः एव नः स्वतः सिद्धः अहं शब्दलक्ष्यार्थः। विरामः। सः एव नः स्वतः सिद्धः अहं शब्दलक्ष्यार्थः। स्वतः सिद्धः अहं शब्दलक्ष्यार्थः इति अध्याहारः। यः नामादिभ्यः परः छान्दोग्ये सप्तमेऽध्याये केचन पर्यायाः सन्ति। तत्र नामादिप्राणान्ताः केचन पदार्थाः उत्तरोत्तरभूयस्त्वेन श्रुताः सन्ति। तेषु प्राणादपि भूयः कः इत्युक्ते तत्रोक्तं वर्तते भूमा इति। भूमा इत्युक्ते ब्रह्म सत् स एव प्राणान्तेभ्यः परः उत्कृष्टः भूमा इति तत्र प्रतिपादितो वर्तते। यः नामादिभ्यः परः भूमा निष्कलः
ಅಯಂ ಭೂಮಾ ನಿಷ್ಕಲೋ ಭವತಿ, ನಿರವಯವೋ ಭವತಿ. ಅಕಾರಕಃ ಅಯಂ ಕಾರಕೋ ನ ಭವತಿ, ಅಸ್ಯ ಕಾರಕಂ ನ ಅಯಂ ಕಾರಕಂ ನ ಭವತಿ. ಇತ್ಯುಕ್ತೆ ಕ್ರಿಯಾಕಾರಕಫಲಭೇದ ವಿಲಕ್ಷಣಃ ಅಯಮಾತ್ಮ ಭೂಮಾಖ್ಯಃ. ಅಕ್ರಿಯಃ ಅಕ್ರಿಯಃ ಅಕಾರಕಃ. ಸಹ ಏವ ಆತ್ಮವತಾಂ ಆತ್ಮ, ಸರ್ವೇಷಾಂ ಆತ್ಮವತಾಂ ಅಯಮೇವ ಆತ್ಮ. ಅನೇನೈವ ಸರ್ವೇ ಆತ್ಮವಂತೋ ಭವಂತಿ. ಬ್ರಹ್ಮಾದಿಸ್ತಂಭಪರ್ಯಂತಾನಿ ಸರ್ವಾಣಿ ಭೂತಾನಿ ಅನೇನ ಭೂಮ್ನಾ ಏವ ಆತ್ಮವಂತೋ ಭವಂತಿ ಇತಿ ಕೃತ್ವಾ ಅಯಂ ಸರ್ವೇಷಾಂ ಆತ್ಮವತಾಂ ಆತ್ಮ. ಸ ಏವ ನಃ ಸ್ವತಃ ಸಿದ್ಧಃ ಅಹಂ ಶಬ್ದಲಕ್ಷ್ಯಾರ್ಥಃ. ಸಹ ಏವ ಸ್ವತಃ ಸಿದ್ಧಃ, ಸ್ವಪ್ರಕಾಶತ್ವಾತ್ ಅಯಂ ಸ್ವತಃ ಸಿದ್ಧಃ. ತಸ್ಮಾತ್ ಅಹಂ ಶಬ್ದಲಕ್ಷ್ಯಾರ್ಥೋ ಭವತಿ ಅಯಮಾತ್ಮ. ತತ್ರ ವ್ಯಾಖ್ಯಾನಂ. ಏವಂ ಅಹಂ ಶಬ್ದವಾಚ್ಯಂ ದರ್ಶಿತಂ. ಪೂರ್ವಸ್ಮಿನ್ ಶ್ಲೋಕೆ ಅಹಂ ಶಬ್ದವಾಚ್ಯಾರ್ಥೋ ದರ್ಶಿತಃ. ಇದಾನೀಂ ಪ್ರಶ್ನಪೂರ್ವಕಂ ಲಕ್ಷ್ಯಂ ದರ್ಶಯತಿ. ಕೀದೃಗ್ ಇತಿ. ತತ್ರ ಲಕ್ಷ್ಯಾರ್ಥವಿಷಯಕಃ ಪ್ರಶ್ನಃ ಕೀದೃಗ್ ಅಯಂ ಕೀದೃಕ್ ಪುನರ್ವಸ್ತು ಲಕ್ಷ್ಯಂ ಇತಿ. ತಸ್ಯೋತ್ತರತ್ವೇನೋಚ್ಯತೆ ನಾಮಾದಿಭ್ಯಃ ಪ್ರಾಣಾಂತೇಭ್ಯಃ ಪರಃ. ಪರಃ ಇತ್ಯುಕ್ತೆ ಅನ್ಯಃ. ನಾಮಾದಿಭ್ಯಃ ಪ್ರಾಣಾಂತೇಭ್ಯಃ ಪರಃ ಅನ್ಯಃ. ಯತ್ರ ನಾನ್ಯತ್ ಪಶ್ಯತೀತ್ಯಾರಭ್ಯ ಸ ಭೂಮೇತ್ಯುಕ್ತಲಕ್ಷಣಃ. ಸಹ ನಾಮಾದಿಪ್ರಾಣಾಂತೇಭ್ಯಃ ಅನ್ಯಃ ಕೀದೃಶಃ ಇತಿ ಚೇತ್ ಭೂಮಾ ಇತಿ ಉಕ್ತಲಕ್ಷಣಃ. ತತ್ರ ತಸ್ಯ ಲಕ್ಷಣಂ, ತಸ್ಯ ಭೂಮ್ನಃ ಲಕ್ಷಣಂ ತತ್ರ ಛಾಂದೋಗ್ಯಸ್ಯ ಸಪ್ತಮೇಧ್ಯಾಯೇ ಶ್ರುತಂ ವರ್ತತೆ. ಯತ್ರ ನಾನ್ಯತ್ ಪಶ್ಯತಿ ನಾನ್ಯತ್ ಶೃಣೋತಿ ನಾನ್ಯದ್ವಿಜಾನಾತಿ ಸ ಭೂಮಾ ಇತಿ. ಯತ್ರ ನಾನ್ಯತ್ ಪಶ್ಯತಿ, ಅನ್ಯಃ ಅನ್ಯತ್ ನ ಪಶ್ಯತಿ, ಅನ್ಯಃ ಅನ್ಯತ್ ನ ಶೃಣೋತಿ, ಅನ್ಯಃ ಅನ್ಯನ್ನ ವಿಜಾನಾತಿ ಇತ್ಯುಕ್ತೆ ತತ್ರ ದ್ವೈತಂ ನಾಸ್ತಿ ಇತ್ಯಭಿಪ್ರಾಯಃ. ಯತ್ರ ದ್ವೈತಂ ನಾಸ್ತಿ ಸಹ ಭೂಮಾ ಇತಿ ಉಕ್ತಲಕ್ಷಣಃ. ಏವಂ ತಸ್ಯ ಲಕ್ಷಣಮುಕ್ತಂ ವರ್ತತೆ. ಸಹ ಭೂಮಾ ಏವ ಅತ್ರ ನಿರ್ದಿಶ್ಯತೆ. ಅತ ಏವ ಕ್ರಿಯಾಕಾರಕ ತತ್ಸಾಧ್ಯಫಲಶೂನ್ಯಃ. ದ್ವೈತಾಭಾವಾದೇವ ಯತ್ರ ನಾನ್ಯತ್ ಪಶ್ಯತಿ ನಾನ್ಯತ್ ಶೃಣೋತಿ ಇತಿ ದ್ವೈತಂ ಪ್ರತಿಷಿದ್ಧಂ ವರ್ತತೆ ತಸ್ಮಿನ್ ಭೂಮ್ನಿ. ತಸ್ಮಾದೇವ ಕ್ರಿಯಾಕಾರಕ ತತ್ಸಾಧ್ಯಫಲಶೂನ್ಯಃ. ತತ್ರ ಮೂಲೆ ನಿಷ್ಕಲಃ ಅಕಾರಕಃ ಅಕ್ರಿಯಃ ಇತ್ಯಸ್ತಿ. ತತ್ರ ಭೂಮ್ನಃ ಲಕ್ಷಣಂ ಯದಾ ಅಸ್ಮಾಭಿಃ ಸಾಕ್ಷಾತ್ ದೃಶ್ಯತೆ ತದಾ ನಿಷ್ಕಲಃ ಇತ್ಯವಗಮ್ಯತೆ. ಭೂಮಾ ನಿಷ್ಕಲಃ ಇತಿ.
कुतः तत्र अन्यत्वं नास्ति, भेदो नास्ति। यत्र भेदो नास्ति सः निष्कलः भवितुमर्हति इति निष्कलत्वं ज्ञायते। निष्कलश्चेत् तत्र क्रियाकारकफलभेदोऽपि न भवितुमर्हति। सकले एव क्रियाकारकफलभेदाः सन्ति, निष्कले क्रिया न भवितुमर्हति, कारकत्वमपि तत्र न भवितुमर्हति। सकले एव सावयवे एव वस्तुनि कारकत्वं भवितुमर्हति। यदि अहं कस्याश्चित् क्रियायाः कर्ता भवामि, कदा कर्ता भवितुमर्हामि इति चेत् मम सकलत्वं स्यात्। हस्तपादादीनि स्युः, अथवा मनः स्यात्, अंतःकरणं स्यात्, तदैव मम कर्तृत्वं भवति। निष्कले कर्तृत्वं कदाचिन्न संगच्छते, अथवा कर्मत्वमपि तत्र न भवितुमर्हति इति कृत्वा कारकत्वं नास्ति। सर्वाण्यपि कारकाणि तत्र प्रतिषिद्धानि भवन्ति। निष्कलत्वाद् अकारकत्वम्, अक्रियत्वञ्च अपि च फलत्वं। भूमा कस्याश्चित् क्रियायाः फलम् अपि न भवितुमर्हति। स्वतः सिद्धत्वादेव तस्य फलत्वं निषिद्धं भवति। अपि च निष्कलत्वादपि तस्य फलत्वं निषिद्धं भवति। कुतः? यद्यत् कार्यं तत् सकलं स्यात्, तस्य अवयवाः स्युः, कार्यद्रव्यस्य अवयवाः भवन्ति। अस्य तु निष्कलत्वात् कार्यद्रव्यत्वं न भवितुमर्हति इति कृत्वा अफलम् इत्यप्यवगन्तव्यम्। अकारकः अक्रियः इत्येतदत्र उक्तं वर्तते। अफलत्वम् इत्युक्ते तस्य फलत्वं नास्ति इत्यभिप्रायः। आत्मा फलं न भवति इति। अत एव क्रियाकारकतत्साध्यफलशून्यः सर्वेषाम् आत्मवतामात्मा, सर्वेषां ब्रह्मादिस्तम्भपर्यन्तानाम् आत्मवताम् आत्मा अयमेव। अनेनैव आत्मना सर्वे आत्मवन्तो भवन्ति। यदि कश्चिदुच्यते, कश्चिद्वदति मम आत्मा अस्ति इति, तदा सः आत्मा कः? अयमेव। यः कोऽपि ब्रूयात्, ज्ञानी वा अज्ञानी वा, यः कोऽपि आत्मा अस्तीति वदति, मम आत्मा अस्ति इति, कश्चन न जानाति मम आत्मा कः इति। मम आत्मा भद्रसेनः इति वचनं वर्तते। मम पुत्रः एव मम आत्मा, मम वित्तमेव मम आत्मा इति केचन वदन्ति। किन्तु वस्तुतः अन्येषां तु केषाञ्चित् आत्मा एव नास्तीति मतमपि वर्तते। आत्मा अस्ति वा इति केचन जनाः पृच्छन्ति। बहवः आत्मा नाम कश्चित् अस्ति इत्येव न जानन्ति बहवो जनाः। अपि च ये अस्तीति चिन्तयन्ति तेषामपि मते आत्मा परिच्छिन्नः अन्यः कश्चित् स्यात्। मम आत्मा परिच्छिन्नः कश्चिदिति अन्येषां मतं, परलोकगामी इति केषाञ्चिन्मतं। किन्तु वस्तुतः सर्वेषाम् आत्मवताम् आत्मा कः इत्युक्ते अयमेव भूमा। भूमा एव सर्वेषाम् आत्मा, न तु परिच्छिन्नः कश्चित्। स एव लक्ष्यः, सः एव अहं शब्दस्य लक्ष्यार्थः इत्यर्थः।
ननु प्रमाणान्तरः अत्र कश्चन प्रश्नः उदीयते। ननु प्रमाणान्तरसिद्धस्य लक्ष्यत्वात् ब्रह्मणः प्रमाणान्तरसिद्ध्यभावात् कथं लक्ष्यत्वम् इत्याशङ्क्य इति प्रश्नः। अयं प्रश्नः अवगन्तव्यः। अत्र ब्रह्म अहं शब्दस्य लक्ष्यार्थः इत्युक्तम्। यदि किञ्चित् लक्ष्यार्थो भवेत् सः लक्ष्यार्थः प्रमाणान्तरसिद्धः एव भवितुमर्हति। इत्युक्ते प्रमाणान्तरसिद्धः एव कश्चिदर्थः लक्ष्यार्थो भवितुमर्हति। यथा दृष्टान्तः मयोच्यते, गङ्गायां घोषः इति वदामः। गङ्गायां घोषः इति, गङ्गायाम् इत्युक्ते गङ्गायाम् इति तत्र गङ्गाशब्दो वर्तते। गङ्गाशब्दस्य सम्बन्धः घोषः इत्यनेन शब्देन सह वर्तते। घोषः इत्युक्ते घोषो नाम जनपदः इत्युच्यते। कश्चित् जनपदः ग्रामम् इति चिन्तयामः। ग्रामः वर्तते, कश्चित् ग्रामः गङ्गायां वर्तते इति। गङ्गायां ग्रामः स्थातुमर्हति वा इति चेत् न स्थातुमर्हति। कुतः? गङ्गा इत्युक्ते तस्य वाच्यार्थः कः? गङ्गाशब्दस्य वाच्यार्थः कः? जलप्रवाहः। जलप्रवाहः गङ्गाशब्दस्य वाच्यार्थः, साक्षादर्थः। तत्र ग्रामः न स्थातुं शक्नोति, जले ग्रामः स्थातुं न शक्नोति। तस्मात् वाच्यार्थः स्वीक्रियते चेत् गङ्गाशब्दस्य अस्मिन् वाक्ये, गङ्गायां घोषः इत्यस्मिन् वाक्ये गङ्गाशब्दस्य वाच्यार्थः स्वीक्रियते चेत् किं भवति? तत्र योग्यता नास्ति इत्युच्यते। तत्र दोषः कः इत्युक्ते योग्यता नास्ति, अन्वययोग्यता नास्ति। पदार्थस्य अन्वये यदि योग्यता स्यात् तदा एव सः पदार्थः स्वीकर्तुं शक्यते। यथा अग्निना सिञ्चति इत्यस्ति। अग्निना सिञ्चति, अग्निना सेचनं कर्तुं शक्यते वा? न शक्यते। जलेन सिञ्चति इति तु सम्यक्। अग्निना सिञ्चति अथवा अग्निं खादति इति वदामः। सः अग्निं खादति, त्वं किं खादसि इति पृष्टे सति अहम् अग्निं खादामि एवं वक्तुं शक्यते वा? न शक्यते। कुतः? तत्र योग्यता नास्ति। अग्निः भक्षणयोग्यः पदार्थो न भवति इति कृत्वा तत्र योग्यता नास्ति। तस्मादेव तथैव यदा गङ्गायां घोषः इति वदामः तदा यदि गङ्गाशब्दस्य वाच्यार्थः स्वीक्रियते चेत् तत्र अन्वययोग्यता नास्ति। घोषः इत्यनेन सह, घोषः इत्यस्य अर्थेन सह गङ्गाशब्दस्य अर्थस्य अन्वययोग्यता नास्ति। तस्मादेव तत्र वाच्यार्थः त्याज्यो भवति। वाच्यार्थं त्यक्त्वा तत्सम्बद्धे गङ्गातीरे लक्षणा क्रियते।
इति कृत्वा गंगातीरं तत्र लक्षणया बोध्यते गंगाशब्देन। तत्र गंगातीरं तु प्रमाणान्तरगम्यं भवति खलु। प्रत्यक्षप्रमाणेन अस्माभिः गंगातीरं वर्तते इत्येतत् ज्ञायते। प्रत्यक्षप्रमाणेन गंगातीरं दृश्यते, तत्तीरं गंगा संबद्धम् इत्यपि प्रत्यक्षप्रमाणेन ज्ञायते। किन्तु अत्र ब्रह्म प्रमाणान्तरगम्यं नास्ति। ब्रह्म अपि प्रमाणान्तरगम्यं न भवति। ब्रह्मणः अर्थान्तरेण संबन्धः अपि प्रमाणान्तरगम्यो न भवति। इति कृत्वा कथं लक्षणया ब्रह्म केनचित् शब्देन बोध्यते इति प्रश्नः अत्र। इत्युक्ते तत्र यत्र यत्र लक्षणया बोध्यत्वम् अथवा लक्ष्यत्वं, यत्र यत्र लक्ष्यत्वं तत्र तत्र प्रमाणान्तरावगतत्वम् इति पूर्वपक्षिणा कश्चित् नियमः स्वीक्रियते। यत्र यत्र लक्ष्यत्वम् इत्युक्ते लक्षणया लक्ष्यार्थत्वं, यत्र यत्र लक्ष्यार्थत्वं तत्र तत्र प्रमाणान्तरगम्यत्वम्। प्रमाणान्तरगम्यत्वम् इत्युक्ते शब्देतरप्रमाणगम्यत्वम् इत्यभिप्रायः। प्रमाणान्तरगम्यत्वम् इमां व्याप्तिं स्वीकृत्य पूर्वपक्षिणा अनुमानः क्रियते, ब्रह्म लक्ष्यार्थो न भवितुमर्हति। हेतुः प्रमाणान्तरागम्यत्वात् इति। प्रमाणान्तरागम्यत्वात् व्यतिरेकेण गंगादिवत् इति। गंगातीरादिवत्, व्यतिरेकेण गंगातीरादिवत् इति अनुमानः पूर्वपक्षिणा क्रियते। तत्र प्रमाणान्तरसिद्धस्य लक्ष्यत्वात्, यत्र लक्ष्यत्वं वर्तते तत्र प्रमाणान्तरसिद्धत्वं स्यात्। ब्रह्मणः प्रमाणान्तरसिद्ध्यभावात् ब्रह्म केनचिदन्येन प्रमाणेन न ज्ञायते। वेदान्तभिन्नेन प्रमाणेन ब्रह्म न ज्ञायते। तस्मात् कथं लक्ष्यत्वं, ब्रह्मणः लक्ष्यत्वं कथं भवितुमर्हति इत्याशंका जाता इति प्रश्नः सञ्जातः। तत्र तस्योत्तरं श्लोके नास्ति, अस्य उत्तरं श्लोके नास्ति, श्लोकात् बहिरेव अस्माभिः अस्य उत्तरम् अवगन्तव्यं वर्तते। लक्ष्यत्वे शब्द व्यतिरेकेणैव सिद्धत्वं प्रयोजकं न तु प्रमाणान्तरसिद्धत्वं। लक्ष्यत्वे किं प्रयोजकं? पूर्वपक्षिणा किं चिन्तितं? प्रमाणान्तरसिद्धत्वं लक्ष्यत्वे प्रयोजकम् इति। किन्तु वयं ब्रूमः लक्ष्यत्वे प्रयोजकं प्रमाणान्तरसिद्धत्वं नास्ति, किन्तु शब्दव्यतिरेकेणैव सिद्धत्वं लक्ष्यत्वे प्रयोजकम्। तत् प्रमाणेन सिद्धत्वं वा स्यात्, प्रमाणं विनैव सिद्धत्वं वा स्यात्, शब्दव्यतिरेकेण सिद्धत्वं लक्ष्यत्वे प्रयोजकम्।
ಬ್ರಹ್ಮ ಪ್ರಮಾಣಾಂತರ ಸಿದ್ಧಂ ನಾಸ್ತಿ ಕಿಂತು ಬ್ರಹ್ಮ ಶಬ್ದ ವ್ಯತಿರೇಕೇಣೈವ ಸಿದ್ಧಂ ಮಾನವ. ಬ್ರಹ್ಮ ಶಬ್ದ ವ್ಯತಿರೇಕೇಣ ಸಿದ್ಧಂ ಮಾನವ. ಶಬ್ದಂ ವಿನಾಪಿ ಬ್ರಹ್ಮ ಸಿದ್ಧಂ ಮಾನವ ಸಿದ್ಧಂ ವರ್ತತೆ. ತಸ್ಮಾದೇವೋಚ್ಯತೆ ಖಲು ಸ್ವತಃ ಸಿದ್ಧಮಿತಿ. ಸ್ವತಃ ಸಿದ್ಧಂ ಇತ್ಯಸ್ಯ ಕೋರ್ಥಃ ಶಬ್ದ ವ್ಯತಿರೇಕೇಣ ಪ್ರಮಾಣಾಂತರ ವ್ಯತಿರೇಕೇಣ ಏವ ಸಿದ್ಧಮಿತ್ಯೇವ ತಸ್ಯ ಅರ್ಥಃ. ತದೇವ ಬ್ರಹ್ಮಣಃ ತದೇವ ಲಕ್ಷ್ಯಾರ್ಥತ್ವೇ ಪ್ರಯೋಜಕಂ ಭವತಿ. ಯತ್ ಶಬ್ದವ್ಯತಿರೇಕೇಣ ಸರ್ವಥಾ ಅಸಿದ್ಧಂ ವರ್ತತೆ ತತ್ ಲಕ್ಷ್ಯಂ ನ ಭವತಿ ಇತ್ಯೇತದ್ ಅಸ್ಮಾಭಿರಂಗೀಕ್ರಿಯತೆ. ಕಿಂತು ಬ್ರಹ್ಮ ತಥಾ ನಾಸ್ತಿ. ಶಬ್ದವ್ಯತಿರೇಕೇಣ ಸಿದ್ಧಂ ವರ್ತತೆ ಬ್ರಹ್ಮ. ತಸ್ಮಾತ್ ಬ್ರಹ್ಮಣಃ ಲಕ್ಷ್ಯತ್ವಂ ಯುಜ್ಯತೆ ಇತ್ಯಭಿಪ್ರಾಯಃ. ನ ತು ಪ್ರಮಾಣಾಂತರಸಿದ್ಧತ್ವಂ ಇತ್ಯುಕ್ತೆ ಪ್ರಮಾಣಾಂತರಸಿದ್ಧತ್ವಂ ಲಕ್ಷ್ಯತ್ವೇ ಪ್ರಯೋಜಕಂ ನಾಸ್ತಿ. ಸಿದ್ಧತ್ವಮಾತ್ರಂ ಲಕ್ಷ್ಯತ್ವೇ ಪ್ರಯೋಜಕಂ ವರ್ತತೆ. ಸಿದ್ಧತ್ವಂ ಇತ್ಯುಕ್ತೆ ಶಬ್ದವ್ಯತಿರೇಕೇಣ ಸಿದ್ಧತ್ವಂ. ತಸ್ಮಾತ್ ತಚ್ಚ ಅಸ್ಮಾಕಂ ಅಸ್ತಿ. ತಚ್ಚ ಇತ್ಯುಕ್ತೆ ಸಿದ್ಧತ್ವಂ ಬ್ರಹ್ಮಣಃ ಅಸ್ಮಾಕಂ ಅಸ್ತಿ. ಅಸ್ಮಾಕಂ ಮತೆ ಅಸ್ತಿ. ಕುತಃ ತತ್ ಸಿದ್ಧತ್ವಮಸ್ತಿ ಇತಿ ಕಥಂ ಅಸ್ತಿ ಇತ್ಯೇತತ್ ಶ್ಲೋಕೆ ಉಚ್ಯತೆ. ಇತ್ಯಾಹ ಸ್ವತಃ ಸಿದ್ಧ ಇತಿ. ಅತ್ರ ಏತತ್ ಸರ್ವಂ ಕಿಮುಚ್ಯತೆ ಶ್ಲೋಕೆ ಸ್ವತಃ ಸಿದ್ಧಃ ಇತ್ಯಸ್ತಿ. ಸ್ವತಃ ಸಿದ್ಧಃ ಇತಿ ಶಬ್ದಸ್ಯ ಸ್ವಾರಸ್ಯಂ ಕಿಂ ಇತ್ಯೇತದ್ ಅತ್ರ ವ್ಯಾಖ್ಯಾನೆ ಉಚ್ಯತೆ. ತತ್ರ ಸ್ವತಃ ಸಿದ್ಧಃ ಇತಿ ಕಿಮರ್ಥಮುಕ್ತಂ ಇತಿ ಚೇತ್ ತತ್ರ ಈದೃಶಸ್ಯ ಪ್ರಶ್ನಸ್ಯ ಪರಿಹಾರಾರ್ಥಂ ಈದೃಶಸ್ಯ ಆಕ್ಷೇಪಸ್ಯ ಪರಿಹಾರಾರ್ಥಂ ಶ್ಲೋಕೆ ಸ್ವತಃ ಸಿದ್ಧಃ ಇತ್ಯುಕ್ತಂ ವರ್ತತೆ. ಯದ್ಯಪಿ ಬ್ರಹ್ಮ ಪ್ರಮಾಣಾಂತರಸಿದ್ಧಂ ನಾಸ್ತಿ ತಥಾಪಿ ಬ್ರಹ್ಮಣಃ ಲಕ್ಷ್ಯತ್ವಂ ವರ್ತತೆ ಇತ್ಯೇತದ್ ಜ್ಞಾಪಯಿತುಂ ಬ್ರಹ್ಮಣಃ ಸ್ವತಃ ಸಿದ್ಧತ್ವಂ ಉಕ್ತಂ ವರ್ತತೆ. ಅಗ್ರಿಮಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಸಂಬಂಧಃ अष्टपञ्चाशत्तमः श्लोकः. तत्र सम्बन्धः बुद्ध्यादिकर्तृत्वोपाधिम् आत्मानं परिगृह्यैव अन्वयव्यतिरेकाभ्याम् अहं सुखी दुःखी च इति अहंकारादेः अनात्मधर्मत्वमुक्तम्. केवलात्माभ्युपगमे अशक्यत्वात् फलाभावाच्च अथ इदानीम् अविद्यापरिकल्पितं साक्षित्वमाश्रित्य कर्तृत्वाद्यशेषपरिणाम प्रतिषेधार्थम् आह. श्लोकं पठामः. एष सर्वधियान् नृत्तम् अविलुप्तैकदर्शनः वीक्षते वीक्षमाणोऽपि निमिषत्तद्ध्रुवो ध्रुवम्.
एतावत्पर्यन्तम् आत्मनः द्रष्टृत्वं स्वीकृत्य सिद्धान्तिना उक्तं वर्तते। आत्मा द्रष्टा इत्येतत् स्वीकृत्य आत्मनः अहङ्कारादिभ्यः वैलक्षण्यं प्रदर्शितं, विवेकः प्रदर्शितः। इतः परम् आत्मनः द्रष्टृत्वमपि नास्ति इत्येतत् प्रदर्श्यते। तत् कथमित्युक्ते आत्मा साक्षी भवति न तु द्रष्टा इति। वस्तुतः आत्मा द्रष्टापि नास्ति, आत्मा तु साक्षी एव इत्येतद् इतः अग्रे उच्यते। तत्र द्रष्टा इति शब्दस्य साक्षी इत्यस्य शब्दस्य च कः भेदः? द्रष्टा इत्युक्ते किं प्रतीयते अस्माकं? द्रष्टा इत्युक्ते ददृशिक्रियायाः कर्ता इति अर्थः प्रतीयते खलु। तत्र कस्याश्चित् क्रियायाः कर्तृत्वं प्रतीयते द्रष्टा इत्युक्ते। आत्मा दृशिक्रियायाः कर्ता इति अर्थः प्रतीयते। पूर्वं किमुक्तमासीत्? आत्मा द्रष्टा इत्येव अभ्युपेत्योक्तमासीत् पूर्वम्। एतावत्पर्यन्तं यः विचारः कृतः तत्र आत्मनः द्रष्टृत्वम् अभ्युपेत्य विचारः उक्तः आसीत्। इदानीम् आत्मनः द्रष्टृत्वमपि नास्ति इत्येतत् प्रतिपाद्यते। कुतः इत्युक्ते द्रष्टृत्वं नाम दृशिक्रियायाः कर्तृत्वं। यदा आत्मा द्रष्टा इत्युच्यते तदा दृशिक्रियायाः कर्ता इति ज्ञायते, प्रतीयते। साक्षी इत्युक्ते किं प्रतीयते इति चेत् साक्षी इत्युक्ते तत्र दृशिक्रियायाः कर्तृत्वं नास्ति। साक्षिणी कर्तृत्वं नास्ति। साक्षी तु निर्विकारः सन् सर्वं प्रकाशयति। तदेव साक्षिशब्देन स एव अर्थः साक्षिशब्देन प्रतीयते। एवं अन्वय तत्र अध्यारोपापवादाभ्यां निष्प्रपञ्चः प्रपञ्चते इत्युच्यते खलु। पूर्वम् आत्मनि द्रष्टृत्वम् अध्यारोप्य विचारः कृतः। इदानीं तद्द्रष्टृत्वम् अपि निषिध्यते। आत्मनः साक्षित्वं स्वीकृत्य आत्मनः द्रष्टृत्वं निषिध्यते। वस्तुतः आत्मा द्रष्टापि न। कुतो द्रष्टा न भवति इति चेत् आत्मनि दृशिक्रियायाः कर्तृत्वं नास्ति। यदि आत्मनि द्रष्टृत्वं वस्तुतो नास्ति तर्हि आत्मनि द्रष्टृत्वं कथं प्रतीयते? अहं पश्यामि इति वदामः खलु। अहं पश्यामि इति वदामश्चेत् तत्र मम द्रष्टृत्वमस्ति इति व्यवहारो भवति। तादृशः व्यवहारः द्रष्टृत्वव्यवहारः कथं भवति इति चेत् तदेवोच्यते बुद्ध्यादिकर्तृत्वोपाधिम् आत्मानं परिगृह्य एव आत्मनः द्रष्टृत्वं भवति। बुद्ध्यादि कर्तृत्वोपाधिम् आत्मानं परिगृह्य। अज्ञानोत्थः बुद्ध्यादि उपाधिः कर्तृत्वोपाधिः। अत्र कर्तृत्वम् एव उपाधित्वेनोक्तं वर्तते। कर्तृत्वोपाधिः कर्तृत्वम् उपाधिः। उपाधिः इत्युक्ते आत्मनि अध्यस्तम् इत्यर्थः कर्तृत्वम्।
ಕರ್ತೃತ್ವೋಪಾಧಿ ಕುತ್ರ ವರ್ತತೆ ಇತ್ಯುಕ್ತೆ ಬುದ್ಧ್ಯಾದೌ ವರ್ತತೆ. ಬುದ್ಧ್ಯಾದೌ ವರ್ತತೆ ಕರ್ತೃತ್ವೋಪಾಧಿ. ಕರ್ತೃತ್ವಂ ನಾಮ ಕಶ್ಚಿತ್ ಧರ್ಮಃ ಬುದ್ಧ್ಯಾದಿಷು ವರ್ತತೆ. ಅಯಮುಪಾಧಿಃ ಕರ್ತೃತ್ವೋಪಾಧಿಃ ಅಜ್ಞಾನೋತ್ಥಃ ಅಜ್ಞಾನೇನ ಕೃತೋ ಭವತಿ. ಅಜ್ಞಾನೋತ್ಥಃ ಇತ್ಯುಕ್ತೆ ಅಜ್ಞಾನೇನ ಕೃತಃ. ತಾದೃಶಂ ಆತ್ಮಾನಂ ಇತ್ಯುಕ್ತೆ ಅತ್ರ ಕರ್ತೃತ್ವೋಪಾಧಿಃ ಇತ್ಯತ್ರ ಬಹುವ್ರೀಹಿಃ. ಅಜ್ಞಾನೋತ್ಥಃ ಬುದ್ಧ್ಯಾದಿಃ ಕರ್ತೃತ್ವೋಪಾಧಿಃ ಯಸ್ಯ ಸಹ ಅಜ್ಞಾನೋತ್ಥ ಬುದ್ಧ್ಯಾದಿ ಕರ್ತೃತ್ವೋಪಾಧಿಃ ಇತಿ ಬಹುವ್ರೀಹಿ ಸಮಾಸಃ ಆತ್ಮನಃ ವಿಶೇಷಣಂ ಭವತಿ. ಆತ್ಮನಿ ಕರ್ತೃತ್ವೋಪಾಧಿರ್ವರ್ತತೆ. ಅಯಂ ಕರ್ತೃತ್ವೋಪಾಧಿಃ ಬುದ್ಧ್ಯಾದಿಃ ಬುದ್ಧ್ಯಾದಯಃ ಏವ ಕರ್ತೃತ್ವೋಪಾಧಿಃ ಇತ್ಯುಕ್ತೆ ಕರ್ತೃತ್ವಪ್ರಯೋಜಕಃ ಉಪಾಧಿಃ. ಆತ್ಮನಿ ಯಃ ಉಪಾಧಿಃ ಕರ್ತೃತ್ವಂ ಪ್ರಯೋಜಯತಿ ಕರ್ತೃತ್ವಂ ಅಧ್ಯಸ್ಯತಿ ತಾದೃಶಃ ಉಪಾಧಿಃ ಕರ್ತೃತ್ವೋಪಾಧಿಃ. ಅಯಮುಪಾಧಿಃ ಅಜ್ಞಾನೋತ್ಥಃ ಅಜ್ಞಾನಾತ್ ಸಂಜಾತಃ. ತಾದೃಶಂ ಆತ್ಮಾನಂ ಪರಿಗೃಹ್ಯ ಏವ ಏತಾವತ್ಪರ್ಯಂತಂ ಈದೃಶಂ ಆತ್ಮಾನಂ ಪರಿಗೃಹ್ಯ ಇತ್ಯುಕ್ತೆ ಕರ್ತೃತ್ವೋಪಾಧಿಮಂತಂ ಉಪಾಧಿಮಂತಂ ಆತ್ಮಾನಂ ಪರಿಗೃಹ್ಯ ಇತ್ಯುಕ್ತೆ ತಥಾ ಸ್ವೀಕೃತ್ಯ ತಥಾ ಅಭ್ಯುಪೇತ್ಯ ಅನ್ವಯವ್ಯತಿರೇಕಾಭ್ಯಾಂ ಏತಾವತ್ಪರ್ಯಂತಂ ಅನ್ವಯವ್ಯತಿರೇಕಃ ಪ್ರದರ್ಶಿತಃ. ಅನ್ವಯವ್ಯತಿರೇಕಾಭ್ಯಾಂ ಅಹಂ ಸುಖೀ ದುಃಖೀ ಚ ಇತಿ ಅಹಂಕಾರಾದೇಃ ಅನಾತ್ಮಧರ್ಮತ್ವಂ ಉಕ್ತಂ. ಅಹಂ ಸುಖೀ ದುಃಖೀ ಚ ಇತಿ ಯದಾ ವಯಂ ಅಹಂ ಸುಖೀ ಅಹಂ ದುಃಖೀ ಇತ್ಯೇವಂ ವದಾಮಃ ತದಾ ತತ್ರ ಅಹಂ ಇತಿ ಇತ್ಯಸ್ಯ ಕೋರ್ಥಃ ಅಹಂಕಾರಃ. ಸುಖಿತ್ವೇನ ದುಃಖಿತ್ವೇನ ಚ ವಸ್ತುತಃ ಯದ್ಭಾತಿ ಯಃ ಭಾತಿ ಸಹ ಅಹಂಕಾರಃ. ಅಹಂ ಸುಖೀ ದುಃಖೀ ಚ ಇತಿ ಸುಖಿತ್ವೇನ ದುಃಖಿತ್ವೇನ ಚ ಪ್ರತೀಯಮಾನಃ ಯಃ ಅಹಂಕಾರಃ ವರ್ತತೆ ತಸ್ಯ ಅಹಂಕಾರಸ್ಯ ಅಪಿ ಚ ಅಹಂಕಾರ ಸಂಬದ್ಧಸ್ಯ ಅನ್ಯಸ್ಯ ಚ ಇಂದ್ರಿಯಾಣಾಂ ಮಮಕಾರಸ್ಯ ಇಂದ್ರಿಯಾಣಾಂ ಶರೀರಸ್ಯ ಏತೇಷಾಂ ಸರ್ವೇಷಾಂ ಚ ಅನಾತ್ಮಧರ್ಮತ್ವಂ ಉಕ್ತಂ. ಏತೇಷಾಂ ಅನಾತ್ಮಧರ್ಮತ್ವಂ ಏತಾವತ್ಪರ್ಯಂತಂ ಪ್ರತಿಪಾದಿತಂ. ಅಹಂಕಾರಾದೀನಾಂ ಅನಾತ್ಮಧರ್ಮತ್ವಂ ಏತಾವತ್ಪರ್ಯಂತಂ ಪ್ರತಿಪಾದಿತಂ. ಕಿಂತು ತತ್ರ ಆತ್ಮನಃ ದ್ರಷ್ಟೃತ್ವಂ ನ ನಿರಸ್ತಂ. ಯದ್ಯಪಿ ಸೂಕ್ಷ್ಮೇಕ್ಷಿಕಯಾ ದೃಶ್ಯಮಾನೆ ದ್ರಷ್ಟೃತ್ವಮಪಿ ಅರ್ಥಾತ್ ನಿಷಿದ್ಧಂ ವರ್ತತೆ. ಯದಾ ಅಹಂಕಾರಃ ಏವ ಆತ್ಮಧರ್ಮೋ ನಾಸ್ತೀತ್ಯುಚ್ಯತೆ ತದಾ ದ್ರಷ್ಟೃತ್ವಂ ಪ್ರಾಯಃ ನಿಷಿದ್ಧಂ ಭವತಿ. ಲಕ್ಷಣಯ ಅರ್ಥಾತ್ ನಿಷಿದ್ಧಂ ಭವತಿ. ಕಿಂತು ಸಾಕ್ಷಾತ್ ತಸ್ಯ ನಿಷೇಧಃ ಕರ್ತವ್ಯಃ ಇತಿ ಕೃತ್ವಾ ಇದಾನೀಮುಚ್ಯತೆ ಕೇವಲಾತ್ಮಾಭ್ಯುಪಗಮೇ ಅಶಕ್ಯತ್ವಾತ್ ಫಲಾಭಾವಾಚ್ಚ. ಕೇವಲಾತ್ಮಾಭ್ಯುಪಗಮೇ ಅಶಕ್ಯತ್ವಾತ್
ಫಲಾಭಾವಾಚ್ಚ ಕೇವಲಃ ಆತ್ಮ ಅಭ್ಯುಪಗಮ್ಯತೆ ಚೇತ್ ತತ್ರ ದ್ರಷ್ಟೃತ್ವಂ ನ ಶಕ್ಯತೆ. ತತ್ರ ಕೇವಲಸ್ಯ ಆತ್ಮನಃ ದ್ರಷ್ಟೃತ್ವಂ ನ ಶಕ್ಯತೆ. ಫಲಾಭಾವಾಚ್ಚ ಫಲಾಭಾವಾಚ್ಚ एतद् व्याख्याने स्पष्टीक्रियते. ವ್ಯವಹಾರ ಸಾಧ್ಯ ಫಲಾಭಾವಾಚ್ಚ ಇತಿ ಶುದ್ಧೇ ಅಭ್ಯುಪಗತೆ ವ್ಯವಹಾರ ಫಲಸ್ಯ ಪೂರ್ವಮೇವ ಪ್ರಾಪ್ತತ್ವಾದಿತ್ಯಭಿಪ್ರಾಯಃ. ಏತತ್ ಅಗ್ರಿಮೇ ಪಾಠೆ ವಿಸ್ತರೇಣ ದೃಶ್ಯತೆ. ಇದಾनीं ಸ್ಥಾಪಯಾಮಃ. ಓಂ ಪೂರ್ಣಮದಃ ಪೂರ್ಣಮಿದಂ ಪೂರ್ಣಾತ್ ಪೂರ್ಣಮುದಚ್ಯತೆ ಪೂರ್ಣಸ್ಯ ಪೂರ್ಣಮಾದಾಯ ಪೂರ್ಣಮೇವಾವಶಿಷ್ಯತೆ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಧನ್ಯವಾದ ಸ್ವಾಮೀಜಿ. ನಾರಾಯಣ ನಾರಾಯಣ.